ॐ वासुदेवं हृषीकेशं वामन जलाशयिनं जनार्दनं नृसिंह च श्रीपतिं गरुडध्वज वराहं पुण्डरीकाक्षं नृसिंह नारकान्तकम् अव्यक्तं शाश्वतः कृष्णमनन्तं मदनाव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं श्रीनृसिंहकं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं हिरण्याक्षविदारणं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं रामं रामं हयग्रीवं भीमं रौद्रं भवद्भवं श्रीनाथं श्रीधरं श्रीसं मङ्गलं मङ्गलायुधं दामोदरं दामोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं मानवं वसुदेवजं हिरण्यरेतः सन्दीप्तं पुराणः पुरुषोत्तमम् सकलं निष्फलं सुधं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभ मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपं च सर्वसं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परं प्रभु योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतेशं वन्दे भूतमयं विभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् झपठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा नरसिंहं समाप्नुयात्। इति श्री विष्णुपुराणे श्री नृसिंह शतनाम स्तोत्रम्।